एकात्म दश स्तोत्र ॐ सच्चिदानंद नमोस्तु परमात्मने ज्योतिर्मय स्वरूपाय विश्वमंगल्य मूर्ते प्रकृते पंचभूतानि ग्रहा लोका स्वरास्तथा कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम् रत्नाकराधौतपदाम् हिमालय किरीटिनीम् वन्दे भारतमातरम् महेन्द्रो मलयः सह्यो देवतात्मा हिमालयः ध्येयोरैवत गोविन्ध्यो गिरीशाराविस्ता गंगा सरस्वती सिंधु ब्रह्मपुत्रश गंडकी रेवा कृष्णा गोदा महानदी अयोध्या मथुरा माया काशी कांची अवंतिका वैशाली द्वारिका पुरी ध्येयाक्षशिगया प्रयागः पाटलीपुत्रम् विजयानगरम् महत् इन्द्रप्रस्थम् सोमनाथः तथा मृतसरस्प्रियम् चतुर्वेधा पुराणानि सर्वोपनिषतथा रामायणम् च गीता सद्दर्शनानि च जैनागमास्त्रिपिटका गुरुग्रन्थः सताङ्गिरः एष ज्ञानविधिः श्रेष्ठः श्रद्धेयो हृदि सर्वदा अरुन्धतनुसूया च सावित्री जानकी सती द्रौपदी कण्णकी गार्गी मीरा दुर्गावती तथां लक्ष्मीरहन्या चन्नम्मा रुद्रमाम्बा निवेदिता शारदा च प्रणम्या मातृदेवता श्रीरामो भरतकृष्णो भीष्मो धर्मस्थार्जुनः वाक्कन्येयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमान् जनको व्यासो वसिष्ठश्च शुको बलिः दधीची विश्वकर्माणौ पृथुवाल्मीकिभार्गवाः भगीरथश्चैकलव्यो मनुर्धन्वन्तरिस्तथा शिभिश्चरन्तिदेवश्च पुराणोद्गीतकीर्तयः बुद्ध्वा रक्षः पाणिनिश्च पतञ्जलिः शृङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ झलेलालोतचैतन्यः निरुवल्लुवरस्तथा नायन्मारालमाराश्च कम्बश्च बसवेश्वरः देवलो रविदासश्च कबीरो गुरुनानकः नरसिस्तुलसीदासु दशमेषो दृढौ रतः श्रीमच्छङ्करदेवश्च बन्धु सायणमाधवौ ज्ञानेश्वरस्तु कारामो रामदासः पुरन्दरः विरसा सहजानन्दो रामानन्दस्तथा महान् वितरन्तु सदैवैते दैवीं सद्गुणसम्पदम् हरतर्षिः कालिदासः श्रीभोजो सूरदासस्त्यागराजो रसखानश्च सत्कविः रविवर्मा भातखण्डे भाग्यचन्द्रः स भूपतिः कलावन्तश्च विख्याता स्मरणीया निरन्तरम् अगस्त्यः कम्बुकौण्डिन्यौ राजेन्द्रस्योलवंशजः अशोकः पुष्यमित्रश्च खारवेरः सुनीतिमान् चाणक्य चंद्रगुप्त चक्रमशा चा, समुद्रगुप्त श्रीहर्ष शैलेन्द्रो वक्ल लाचित भास्कर वर्मा यशोधर्मा चूणी श्रीकृष्ण देवरायच ललितादिनायक रणजित सिंह वीरा विख्यात विक्रमा वैज्ञानिकुतुस्तथ चलको भास्करचार्यों वराह मिरासुदी नागाजुनो भरद्वाजा आर्यभट्टो वसुर्बुद रामश्च रामानुजादयः रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः रामतीर्थो रविन्दश्च विवेकानन्दबुद्यशाः दादाभाई गोपबन्धुः तिलको गान्धिरातृताः रमणो मालवीयश्च श्री भारती सुभाष प्रणवानन्दः क्रांतिवीरो विनायकः ठक्करो भीमरावश्च पुले नारायणो गुरुः संघशक्ति प्रणेतारौ केशवो माधवस्तथा स्मरणीया सदैवेति नवचैतन्यदायकाः अनुक्ता ये भक्ता प्रभुचरण संसक्त हृदय अनिर्दिष्टा वीरा अर मुद्वस्त ऋपवर्ता सुतक विज्ञान निपुण नमस्तेभ्यो भूया सकल सुजनेभ्य प्रतिदिन इदमेका स्त्रोत्र सदा पठे स राष्ट्रधर्मनिष्ठावान् अखण्डम् भारतम् स्मरे भारतमाता की जय